अथ नारायणी कवच। ॐ हरिर्वीरदाधया नमः सर्वरक्षां नय साताङ्गगृहपद्भः पतगेन्द्रः पृष्ठे दारा हरिचर्माः सिगदेषु चापः पाशान दधानुवष्टगुणो वष्टबाहुः जलेषु मां रक्षतु मतशयः मूर्तिः यार्दो गणे भयो वरुणस्य पाशात् स्थलेषु मायाहवटो वामनो वयातः त्रिविक्रमः खेवतो विश्वरूपः दुर्गे सवटवयाजिमुखादिषु प्रभोः पायाननृसिंहो हसुरयूथपारिः अभिमोगचतो यस्य महाटट्टहासं दिशोह विनेन्दो नर्यः पतंस च गर्भाः रक्षतवसौह माधवनिह यज्ञकल्पः स्वदंसट्रहयो ननीतधरो वराह रामोह द्रिकूटे सवथः विप्रावासे सलक्ष्मणो व्यादः भरताग्रजो समानः मामुग्रधर्माः खीलातः प्रमादाः नानारायणः पातु हनरसचहासात् दतक्सत्वः योगादथः योगनाथः पायादः गुणेशः कपिलः कर्मबन्धातः सनत्कुमारो वतोह कामदेवाः यद्यर्शीर्षां मां पथिं देवहेलनाथः देवर्षिवर्यः पुरुषाचार्यनान्तरात् कुर्मो हरिर्मां निरयाददेशात् धन्वन्तरिर्भगवान् पात्वपथायादः द्वान्द्वादः भयादृशभोह निर्जितात्मा यज्ञसचः लोकादवाता जजनान्तादः वलोह गणाः क्रोधवसादहीन्द्रः द्वैपायनोह भगवान् प्रबोधादः बोधादस्तोह पाखण्डगणात् प्रमादातः कलिकः कलेह कालमलातोः प्रपातो धर्मावनायोरूह कृतावतारः मां केशवोह गदाया अप्रातरव्यादः गोविन्दः सङ्गवामावक्तवेणुः नारायणः ब्राह्मणः उदाशक्तिः मर्धया निन्दिनेः विष्णोररिन्द्रपाणिः देवोपराहणेह मधुहोग्रधन्वाः सायां त्रिधामावतोह माधवो मामः दोषे हृषीकेशः उत्तरार्धरात्रेः निशीथः एकोऽवतोह पद्मनाभः श्रीवत्सधामा पररात्रैर्सह प्रतयूषः ईर्षोऽसीधरो जनार्दनः दामोदरो वयादः नुसनधन्नयं प्रभातेः विश्वेश्वरोह भगवान् कालमूर्तेः चक्रं युगान्तानलतग्निनेमिः भ्रमतः समन्तादः भगवतः प्रतयोक्तमाः दन्दग्धेह दन्दग्धय हरिसैन्यमाशोः कक्षं यथा वातसको हूताशाः गदे शनिसर्पर्शनविस्फुलिङ्गे निष्पिण्ढीः निष्पिण्ढयः जितप्रियासीः कुष्माण्डवैनायकयक्षरक्षोः भूतग्राहांसचूर्णयः चूर्णयारिणः अत्वं जातु धानः प्रथमथ प्रेतमात्रे पिशाच विप्रग्रह घोरधृष्टाः। दृष्टिनः धरेन्द्रः विद्रावयः कृष्णपूरितोः विश्वास्वनो हरेर्हृदयानि कम्पयनः त्वां तिग्मधाराः शिवरारिसैन्यः अमिष प्रयुक्तोह मम छिन्दि छिन्दि चक्षुंसेह चर्म गच्छत्त चन्द्रछादयः द्वेषामघोनां हरः पापः चक्षुषामः यन्ननो भयं ग्रहे भयो भूता केतुभयो निर्भया एव च सरीसृपे भयो दंष्ट्रीभयो भूते भयो भो भयो एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रः कीर्तनातः प्रयान्तोः संक्षयं सदो येनः श्रेयः प्रतीह प्रकाः गरुडोह भगवान् स्तोत्रस्ततोह वसछन्दोमयः प्रभो रक्ष तव शेषक्रीचक्ष्रे भयो विश्वक्सेनः स्वनामभिः सर्वापदभयो हरिर्नामरूपा नायुधानिनः बोधिदिन्द्रियः मनः प्राणानः प्रान्तुः पार्षदभूषणाः यथा हि भगवानेनः वस्तुतः सदसचयतः सत्येनानेनः नः सर्वो यान्तो नाशहमुपद्रवाः यथैकातमयानुभावानं विकल्परहितः स्वयमः भूषणायुद्धलिङ्खागया लिङ्गाखया धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातुः सर्वे स्वरूपैर्णः सदा सर्वत्र सर्वगः विदीक्षोः दीक्षु धर्ममद्धः समन्नताः दन्तर्वर्हि भगवान् नारसिंहः प्राहापायनलोकभयं स्वनेन स्वतेजसाह ग्रस्तसमस्ततेजा। जय श्री राधे।